श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले। श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं
धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं। धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु
विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु। ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं।
ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं
गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु ऐं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले श्रीगणेशाय स्वाहा मे पातु मस्तकम्। द्वात्रिंशदक्षरो मन्त्रो ललाटं मे सदावतु
एयुं ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं ताल्लुकं पातु विघ्नेशः सन्ततं धरणीतले